अभिवादे अहमस्मिरि च अत्र भवतां भवतीनां च स्वागतं दूरदर्शन वार्ता प्रसारणे अस्मिन् अथ वार्ताः। बिहारस्य सप्त जनपदानां पञ्चपञ्चाशत् स्थानेभ्यः चतुर्थ चरणस्य मतदानम् अद्य वर्तते। शान्तिपूर्ण मतदानार्थं सर्वे प्रबन्धाः सन्ति। रूस देशस्य यात्री विमानं उत्तरी सीनाई क्षेत्रस्य नेखेल क्षेत्र समीपे दुर्घटनाग्रस्तम् अभूत्। विमाने यात्रारताः द्विशताधिक जनाः व्यापादिताः इति आशंक्यते। पेट्रोल तैलस्य मूल्ये अर्ध रूप्यकस्य अपचितिर् घोषिता, परं डीजल तैलस्य मूल्ये किमपि परिवर्तन नास्ति। रेलयान विभागः अद्य प्रभृति एका नूतना योजना आरभ्यते, यस्यां प्रतीक्षारत यात्रिणः आगामी वैकल्पिक रेलयाने आरक्षितासनं लब्धुं शक्यन्ते, यदि तैः विकल्पमिदं चितम्। विकल्पनाम्नि योजनेयं दिल्ली लखनऊ दिल्ली जम्बू मार्गे अद्यतः प्रारभ्यते। सम्प्रति द्रुतवार्ताः। लौहपुरुष सरदार पटेलस्य जन्मोत्सवे कृतज्ञ राष्ट्रेण तस्मै श्रद्धाञ्जलयः समर्पिताः। दिवसोऽयं राष्ट्रियैकता दिवसत्वेन आयोजितः। प्रधानमन्त्रिणा दिल्ल्यां ऐक्यधावनस्य शुभारम्भः कृतः। राजपथे च जनाः ऐक्यार्थं प्रतिज्ञानमपि प्रदत्तम्। दिल्ली उच्च न्यायालयस्य पञ्चाशत् स्थापना वर्षावसरे राष्ट्रपतिना भणितं यत् न्यायपालिका कार्यपालिका विधायिका च परस्परान्ययोः कार्येषु हस्तक्षेपं न कर्तव्यम्। तेनोक्तं यत् न्यायस्य लक्ष्यं सर्वजनानां कृते न्यायं सुलभायितुमस्ति। वित्तमन्त्रिणा अरुण जेटलिना निगदितं यत् प्रवर्तमान वैश्विक वातावरणं नानुकूलं भारतस्य निर्यातापचितौ च परिलक्ष्यतेदम्। तेनोक्तं यत् उद्योगाः राजसहायश्रिताः न भवेयुः। भारतीय विदेश सेवायाः वरिष्ठाधिकारी नव तेज सरना महाभागः ब्रिटेन देशे उच्चायुक्त रूपेण नियुक्तः। अधुना सः विदेश मन्त्रालये पश्चिम दिग्भागाय सचिव आसीत्। भारतीय रिजर्व बैंकस्य प्रमुखेन रघुराम राजनेनोक्तं यत् भारतं केवलं नवोन्मेषत्वेन विकसित देशानां अर्थव्यवस्था सम्मुखीकर्तुं शक्यते। सः दिल्लीस्थ भारतीय प्रौद्योगिकी संस्थानस्य दीक्षांत समारोहं संबोधयति स्म। शारदा प्रवञ्चना प्रकरणे निगृहीतः पश्चिम बंगालस्य प्राक्तन मन्त्री मदन मित्रा प्रत्याभूतिमवाप्नोत्। कोलकाता नगरस्य अलीपोर न्यायालयेन मास दशोपरांतं तस्मै प्रत्याभूतिः स्वीकृता। उत्तर प्रदेशे मन्त्रिमण्डले बृहत् परिवर्तनम् अनुष्ठितम्। एकविंशतिः मन्त्रिणः मन्त्रिमण्डले समाविष्टाः, येषु द्वादश मन्त्रिणः नूतनाः। चीनदेशे भवनध्वंसात् सप्तदश जनाः व्यापादिताः, विंशति जनाः व्रणिताः। दुर्घटनेयं पुनर्निर्माण कार्यावसरे घटिता। रोमानिया देशस्य राजधान्यां बुखारेस्टन नगरस्य नैश विहार केन्द्रे विस्फोटने सप्तविंशतिः जनाः व्यापादिताः, मृतकानां संख्या वर्धिष्यतीति आशंक्यते। सानिया मिर्जा हिंगिस मार्टिनयोर युगलेन वर्षस्य अन्त्य WTA स्पर्धायाः अन्त्यचक्रे प्रविष्टः। उपान्त्यचक्रे ताभ्यां चीनी ताइपे देशस्य चैन स्वसारौ पराभूतौ। वार्ता संस्करणमेतत् सम्पद्यते। अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।